नमो भगवते वासुदेवाय। राजोवाच स्वायम्भुवस्येह गुरो वंशोऽयं विस्तराच्छ्रुतः यत्र विश्वसृजां सर्गो मनोनन्यान् वदस्व नः। यत्र यत्र हरेर्जन्म कर्माणि च महीयसः गृह्णन्ति कवयो ब्रह्मंस्तानि नो वद शृण्वताम्। यद्यस्मिन्नन्तरे ब्रह्मन् भगवान् विश्वभावनः कृतवान् कुरुते कर्ता ह्यतीतेनागतेऽद्य वा। ऋषिरुवाच मनवोऽस्मिन् व्यतीताः षट्कल्पे स्वायम्भुवादयः आद्यस्ते कथितो यत्र देवादीनां च सम्भवः। आकूत्यान् देवहूत्यां च दुहित्रोस्तस्य वै मनोः धर्मज्ञानोपदेशार्थं भगवान् पुत्रतां गतः। कृतं पुरा भगवतः कपिलस्यानुवर्णितम् आख्यास्ये भगवान् यज्ञो यच्चकार कुरुद्वः। विरक्तः कामभोगेषु शतरूपापतिः प्रभुः विसृज्य राज्यं तपसे सभार्यो वनमाविशत्। सुनन्दायां वर्षशतं पदैकेन भुवं स्पृशन् तप्यमानस्ततो घोरमिदमन्वाह भारत। मनुरुवाच येन चेतयते विश्वं विश्वं चेतयतेऽनयम् यो जागर्ति शयानेऽस्मिन्नायन्तं वेद वेदसः। आत्मा वास्यमिदं विश्वं यत्किञ्चिज्जगत्यां जगत् तेन त्यक्तेन भुञ्जीधामा गृधः कस्य स्विद्धनम्। यन्न पश्यति पश्यन्तं चक्षुर्यस्य न रिष्यति तं भूतनिलयं देवं सुपर्णमुपधावत। न यस्याद्यन्तौ मध्यं च स्वः परो नान्तरं बहिः विश्वस्यामोनि यद्यस्माद्विश्वं च तदृतं महत्। स विश्वकायः पुरुहूत ईशः सत्यः स्वयं ज्योतिरजः पुराणः धत्तेऽस्य जन्माद्यजयात्मशक्त्या तां विद्ययोदस्य निरीह आस्ते। अथाग्रे ऋषयः कर्माणि हन्ते कर्महेतवे ईहमानो हि पुरुषप्रायो नीहां प्रपद्यते। ईहते भगवानीशो न हि तत्र विषज्यते आत्मलाभेन पूर्णार्थो नावसीदन्ति येनुतम्। तमीहमानं निरहङ्कृतं बुधं निराशिषं पूर्णमनन्यचोदितं नृञ्चिक्षयन्तं निजवर्त्मसंस्थितं प्रभुं प्रपद्येऽखिलधर्मभावनम्। श्रीशुक उवाच इति मन्त्रोपनिषदं व्याहरन्तं समाहितं दृष्ट्वा सुरायातु धाना जग्धुमभ्यद्रवन् क्षुधा। तांस्तथावसितान् वीक्ष्य यज्ञः सर्वगतो हरिः यामैः परिवृतो देवैर्हत्वा शासत्रिविष्टपम्। स्वारोचिषो द्वितीयस्तु मनुरग्नेः सुतोऽभवत् द्युमत्सुषेण रोचिष्मत्प्रमुखास्तस्य चात्मजाः। तत्रेन्द्रो रोचनस्त्वासीद्देवाश्च तुषितादयः ऊर्जस्तम्भादयः सप्त ऋषयो ब्रह्मवादिनः। ऋषेस्तु वेदशिरसस्तुषितानामपत्न्यभूत् तस्याञ्जज्ञे ततो देवो विभुरित्यभिविश्रुतः। 88 मुनयो ये धृतव्रताः अन्वशिक्षन् व्रतं तस्य कौमारब्रह्मचारिणः। तृतीय उत्तमो नाम प्रियव्रतसुतो मनुः पवनसृञ्जयो यज्ञहोत्राद्यास्तत्सुता नृप। वसिष्ठतनयाः सप्त ऋषयः प्रमदादयः
सत्यावेदश्रुता भद्रा देवा इन्द्रस्तु सत्यजित् धर्मस्य सूनृतायान्तु भगवान् पुरुषोत्तमः सत्यसेन इति ख्यातो जातः सत्यव्रतैः सह सोनृतव्रतदुःशीलानसतो यक्षराक्षसान् भूतद्रुहो भूतगणांस्त्ववधेत् सत्यजित्सखः चतुर्थ उत्तमभ्राता मनुर्नाम्ना च तामसः पृथुख्यातिर्नरः केतुरित्याद्यादश तत्सुताः सत्यकाहरयो वीरा देवास्त्रिशिख ईश्वरः ज्योतिर्धामादयः सप्त ऋषयस्तामसेन्तरे देवा वैधृतयो नाम विधृतेस्तनया नृप नष्टाः कालेन यैर्वेदा विधृताः स्वेन तेजसा तत्रापि जज्ञे भगवान् हरिण्यां हरिमेधसः हरिरित्याहृतो येन गजेन्द्रो मोचितोऽग्रहात् राजोवाच बादरायण एतत्ते श्रोतुमिच्छामहे वयं हरिर्यथा गजपतिं ग्राहग्रस्तममोमुचत् तत्कथासु महत्पुण्यं धन्यं स्वस्त्ययनं शुभं यत्र यत्रोत्तमश्लोको भगवान् गीयते हरिः सूत उवाच परीक्षितैवं स तु बादरायणिः प्रायोपविष्टेन कथासु चोदितः उवाच विप्राः प्रतिनन्द्य पार्थिवं मुदा मुनीनां सदसि स्म शृण्वताम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तरानुचरिते प्रथमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द।